सौन्दर्यमाधुर्यसुधासमुद्रा विनिद्रपद्मासनसन्निविष्टां चञ्चद्विपञ्चीकलनादमुग्धां शुद्धां दधें तर्विसरत्सुगन्धां श्रुतिस्मृतिसत्पदपद्मगन्धी प्रभामयं वाङ्मयमस्तपारं यत्कोणकोणाभिनिविष्टमिष्टं तामम्बिकां सर्वसितां श्रिताः स्मः। नकाम्दि सीकं रवितोतिवेलं तं कौशिकं संस्पृह ये निशातं सावित्रसारस्वत धामपस्यं सस्यं तपो ब्राह्मणमाद्रियेतं श्रीशारदां प्रार्थित सिद्धविद्यां श्रीशारदाम्भोज सगोत्रनेत्रां श्रीशारदाम्भोज निविज्यमानां श्रीशारदां कानुजनिं भजामि। चक्राङ्गराजां चितपादपद्मां पद्मालयाभ्यर्थित सुस्मितश्रीः स्मितश्रिया वर्षित सर्वकामा वामाविधेः पूरयतां प्रियं नः। बाहोरमायाः किल कौशिकोऽसौ हंसो भवत्याः प्रजितो विविक्तः जगद्विधातु महिषी त्वमस्मान् विदेहि सभ्यान्न हि मातरिभ्यान् स्वच्छव्रतः स्वच्छचरित्रचुंचुः स्वच्छान्तरं स्वच्छसमस्तवृत्तिः स्वच्छभवत्याः प्रपदं प्रपन्नः स्वच्छे त्वयि ब्रह्मणि जातु यातु रवीन्दुवह्निद्युतिकारिदीप्रं सिंहासनं संतत वाद्यगानं विदीपयन्मातृकथायामं कारुण्यपूर्णा पृतवारिवाहं शुभ्रां शुभ्र सरोजमुग्धवदनां शुभ्राम्बरालंकृतां शुभ्राङ्गी शुभ्र हास्यविशदां शुभ्रस्रगा शोभिनीं शुभ्रोद्धा मललामधाम महिमां शुभ्रां तरङ्गां गतां शुभ्रां रामभयहारी भवभरितां श्रीभारतीं भावये मुक्तालङ्कृतकुन्तलाङ्कतसरणिं रत्नालिहारावळिं काञ्चीकान्तिवलग्नवयां वज्राङ्गुलीयां गुलिं लीलां चञ्चलोचनां चलल्लोकेशलोलालकां कल्यामां कलयेति वेलमतुलां वित्कल्पवल्लीकलां प्रयतो धारयेद्यस्तु सारस्वतमियं स्तवं सारस्वतं तस्यामः प्रत्यक्ष यचिद्भवेत् वाग्बीज सम्पुटं स्तोत्रं जगन्मातुः प्रसादजं शिवालये जपन्मत्यः प्राप्नुयात् बुद्धिवैभवं सूर्यग्रहे प्रजपितः स्तवः सिद्धिकरः परः वाराणस्यां पुण्यतीर्थे सद्यो वाञ्छितदायकः पादाम्भोजो सरस्वत्याः शङ्कराचार्यभिक्षुणा काशीपीठाधिपतिना गुम्फिता समर्पिता इति काशीपीठाधीश्वर जगद्गुरुशङ्कराचार्यस्वामी श्रीमहेश्वरानन्दसरस्वती विरचितं श्रीसिद्धसरस्वतीस्तोत्रं सम्पूर्णम्।